श्रीं क्लीं ऐं हरं रं मं हं सं तं पं वं वं मं मं हं हं सं सं तं तं पं पं चं चं श्रीं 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 द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमो हृदे भगवते श्रीमते। ॐ ह्रीं क्रों मम पापं खण्डे खण्डे जहि जहि दह दह पच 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 पच। ॐ नमो रं चं चुं श्रीं हं सं चं वं रः यः सः क्षां क्षीं क्षुं क्षं क्षं क्षुं क्षौं क्षं क्षः श्रीं ह्रां ह्रीं ह्रूं श्रैं श्रैं ह्रूं ह्रौं ह्रं ह्रः द्रां द्रीं द्रावय द्रवय नमो हृदे भगवते श्रीमते। ठ ठ अस्माकं श्रीरस्तु प्रतिरस्तु तुष्टिरस्तु पुष्टिरस्तु शान्तिरस्तु कान्तिरस्तु कल्याणमस्तु स्वाहा। एवम् अस्माकं कार्यसिद्ध्यर्थं सर्वविघ्ननिवारणार्थं श्रीमद्भगवत् अनंत सर्वज्ञ परमेष्टि परम पवित्राय नमो नमः। अस्माकं श्री शान्ति भट्टारक पाद पद्म प्रसाद सद्धर्म शिवलायुरारोग्यैश्वर्याभिवृद्धिरस्तु। सद्धर्म सशिष्य परशिष्य वर्गा प्रचलन्तु नः। ॐ वृष्वादे शिवधमान पर्यन्ता चतुर्विंशति अर्हन्तो भगवन्तः सर्वज्ञः परमङ्गलां देह अस्माकम् इहामुत्र च सिद्धिं तन्वन्तु सद्धर्मकार्येषु इहामुत्र च सिद्धिं पृच्छन्तु नः। ॐ नमो हृदय भगवते श्रीमते श्रीमत्पार्श्वतीर्थङ्कराय श्रीमद्नत्रयरूपाय दिव्यतेजोमूर्तये प्रभामण्डलमण्डिताय द्वादशगणसहिताय अनचतुष्टय सहिताय समक्षं केवल ज्ञानलक्ष्मीशोभिताय अष्टादशदोषसहिताय शशिध्वनिसंयुक्ताय परमेष्टि पवित्राय सम्यक् स्वयंभुवे सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रैलोक्यमहिताय अनंत संसार चक्र परिवर्तनाय अनंत ज्ञान दर्शन वीर सुखासत्पदाय त्रैलोक्यवशंकराय सत्यज्ञानाय सत्यब्रह्मणे बृहत्फलामण्डलमण्डिताय ऋषियारिका शावक शाविका प्रमुख चतुसंगोपसर्ग विनाशनाय ज्ञातिकरं शंकराय अचलाय अभवाय अस्माकं श्रेष्ठ श्रीमान गौरव जी रजनी जी मेरू जी सिंहपुरा निवासिना सपरिवार एवं श्रेष्ठ श्रीमान धर्मपाल जी दादरी पांचली मंदिर के सफल जीर्णोद्धार हेतु सपरिवार एवं श्रेष्ठ श्रीमान महेंद्र कुमार जैन जी, ऋषभ कुमार जैन जी, शैलेश जैन जी, पार्श्व जैन जी, गुना निवासीना सपरिवार एवं श्रेष्ठ श्रीमान शिशिर जैन जी, शिरीष जैन जी, नोएडा सेक्टर 79, रीमा जैन जी सपरिवार एवं राष्ट्रीय भारतीय राजनीतिक विकल्प पार्टी के राष्ट्रीय अध्यक्ष योगेंद्र यादव जी के जन्म दिवस के शुभ उपलक्ष्य में एवं बबली जैन जी, श्रीमती ममता जैन जी के जन्म दिवस के शुभ उपलक्ष्य में एवं बबली जैन जी की एवं श्रेष्ठ श्रीमान अशोक कुमार जैन जी एडवोकेट श्रीमती मीना जी आगरा निवासी सपरिवार एवं श्रेष्ठ श्रीमान प्रफुल्ल कुमार जैन जी, श्रीमती उषा जी, राजन जी इंदौर निवासी सपरिवार एवं रिंकी जी, ममता जी, सविता जी, सुनीता जी, रविकांत जी, अभिषेक मवई जी, संदीप जी एवं अभयदानम संयुक्त परिवार से एवं ज्ञानदानम गुरुकुल के समस्त छात्र छात्राएं व्याधिं खिनन्तु व्याधिं खिनन्तु व्याधिं खिनन्तु। सृजनाभिषेक पूजन प्रसंग अस्माकं सेवका।